ॐ आट्टुकालम्बिकायै नमः ॐ देव्यै नमः ॐ देवासुरनमस्कृतायै नमः ॐ दिव्यकारुण्यपीयूषवर्षिण्यै नमः ॐ देवदाधिपायै नमः ॐ देवाधिदेवदयितायै देवा नमः देवालयनिवासिन्यै नमः ॐ देहेश्वर्यै नमः ॐ देशकालरहितायै नमः ॐ रत्नभूषितायै नमः ॐ रहो गुहाविहरणरसिकायै नमः ॐ रसरूपिण्यै नमः ॐ राजीवलोचनायै नमः ॐ जमराळगमनाय नमः ॐ शुभायै नमः ॐ शुभोदर्कक्रियानेत्रै नमः ॐ शुद्धान्तकरणस्थितायै नमः ॐ शुचिस्मिताय नमः ॐ सदाशिवगतिप्रदाननिपुणायै नमः ॐ सत्त्वसाराय नमः ॐ सदा सदादेवीसेविदां त्रिसरुरुहायै नमः ॐ सत्यलोके गिरां देवी नमः ॐ कैलासे सर्वमङ्गलायै नमः ॐ वैकुण्ठे पद्मनिलयायै नमः ॐ सच्चिदानन्दरूपिणी नमः ॐ सर्वसत्त्वेषु शक्तित्रयात्मिकायै नमः ॐ आगमसंस्तुतायै नमः ॐ मन्त्रतन्त्रात्मिकायै नमः ॐ सर्वयन्त्रचैतन्यदायिन्यै नमः ॐ तपस्विलोकानां लोकानां नमः ॐ कीर्तिमदां कीर्त्यै नमः ॐ ॐजस्विनां तेजसे नमः मतिमदां मत्यै नमः ॐ ज्ञानिनां ज्ञानाय नमः ॐ अर्थिनां धनाय नमः ॐ अक्षराणामकाराय नमः ॐ धृतिमदां धृतये नमः ॐ धर्मस्वरूपिण्यै नमः ॐ सर्वकर्मणां हलदायिन्यै नमः ल्यापगातीरवासपरितृप्तहृदन्धरायै नमः ॐ विद्याधिराजहृद्रङ्गलास्य लीलाविधायिन्यै नमः ॐ निर्माया भक्तिसम्प्रीतायै नमः ॐ भक्तानामभयप्रदायै नमः ॐ मघमर्षणमन्त्रादिदेवतायै नमः ॐ मवर्षिण्यै नमः ॐ अनाधीनवचित्तानां चिन्तामणये नमः ॐ मनीश्वराय नमः ॐ सर्वभूतानामीश्वर्यै नमः ॐ नानाकृतये नमः ॐ अनाकृतये नमः ॐ रसनीयगुणारामायै नमः ॐ रसानां रसकारिण्यै नमः ओम् अखण्डकोडिब्रह्माण्ड सृष्टिस्थितिलयात्मिकायै नमः जनोपनीद अबला प्रियाशय